श्रीमद् रामायणे सुन्दरकाण्डे पञ्चत्रिंशः सर्गः। तां तु रामकथां श्रुत्वा वैदेही वानरर्षभात् उवाच वचनं सौम्यम् इदं मधुरया गिरा। क्व ते रामेण संसर्गः कथं जानासि लक्ष्मणं वानराणां नराणां च कथमासीत् समागमः। यानि रामस्य लिङ्गानि लक्ष्मणस्य च वानर तानि भूयः समाचक्ष्व न मां शोकः समाविशेत्। कीदृशं तस्य संस्थानं रूपं रामस्य कीदृशं कथमूरु कथं बाहु लक्ष्मणस्य च संसमे। एवमुक्तस्तु वैदेह्या हनुमान् पवनात्मजः तथो रामं यथा तत्त्वम् आख्यातुम् उपचक्रमे। जानन्ति बत दृष्ट्या मां वैदेही परिपृच्छसि भर्तुः कमलपत्राक्षि संस्थानं लक्ष्मणस्य च। यानि रामस्य छिन्नानि लक्ष्मणस्य च यानि वै लक्षितानि विशालाक्षि वददशृणुतानि मे। रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे। तेजस् आदित्यसङ्काशः क्षमया पृथिवीसमः बृहस्पतिसमो बुद्ध्या यशसा वासवोपमः। रक्षिता जीवलोकस्य स्वजनस्य च रक्षिता रक्षिता स्वस्य वृत्तस्य धर्मस्य च परन्तपः। रामो भामिनि लोकेऽस्मिन् चातुर्वर्ण्यस्य रक्षिता मर्यादानां च लोकस्य कर्ता कारयिता च सः। अर्चिष्मानर्चितो नित्यं ब्रह्मचर्यव्रते स्थितः साधूनाम् उपकारज्ञः प्रचारज्ञश्च कर्मणां राजविद्याविनीतश्च ब्राह्मणानामुपासिता। श्रुतवान् शीलसम्पन्नो विनीतश्च परन्तपः यजुर्वेदविनीतश्च वेदविद्भिः सुपूजितः। धनुर्वेदे च वेदेषु वेदाङ्गेषु च निष्ठितः विपुलांसो महाबाहुः कम्बुग्रीवशुभाननः। गूढशत्रुसुतां रक्षो रामो देवि जनैः श्रुतः दुन्दुभिस्वननिर्घोषः स्निग्धवर्णप्रतापवान् समः समविभक्ताङ्गो वर्णं श्यामं समाश्रितः। त्रिस्थिरस्त्रिप्रलम्बश्च त्रिसमस्त्रिषु चोन्नतः त्रिताम्रस्त्रिषु च स्निग्धो गम्भीरस्त्रिषु नित्यशः। त्रिवलीमां त्यवनतः चतुर्व्यङ्गस्त्रिशीर्षवान् चतुष्कलचतुर्लेखः चतुष्किष्कुश्चतुस्समः। चतुर्दशसमद्वन्द्वः चतुर्दंशच्चतुर्गतिः महोष्टहनुनाशश्च पञ्चस्निग्धोष्टवंशवान्। दशपद्मो दशबृहत् त्रिभिर्व्याप्तो द्विशुक्लवान् षडुन्नतो नवतनुः त्रिभिर्व्याप्नोति राघवः। सत्यधर्मपरः श्रीमान् सङ्ग्रहानुग्रहे रतः देशकालविपाकज्ञः सर्वलोकप्रियं वदः। भ्राता च तस्य द्वैमात्रः सौमित्रिरपराजितः अनुरागेण रूपेण गुणश्चैव तथाविधः। तावुभौ नरसार्दूलौ त्वद्दर्शनसमुत्सुकौ विचिन्वन्तौ महीं कृत्स्नाम् अस्माभिरभिसङ्गतौ त्वामेव मार्गमानौ तौ विचरन्तौ वसुन्धरां तदर्श दुर्मृगपतिं पूर्वजेनावरोपितं
ऋष्यमूकस्य पृष्ठे तु बहुपादपसङ्कुले भ्रातुर्भयार्तमासीनं सुग्रीवं प्रियदर्शनं वयं तु हरिराजं तं सुग्रीवं सत्यशङ्करं परिचर्यास्महे राजात् पूर्वजेनावरोपितं ततस्तौ चिरवसनौ धनुप्रवरपाणिनौ ऋष्यमूकस्य शैलस्य रम्यं देशम् उपागतौ सतौ दृष्ट्वा नरव्याघ्रौ धन्विनो वानरर्षभः अवप्लुतो गिरेस्तस्य शिखरं भयमोहितः ततः स शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः तयोः समीपं मामेव प्रेषयामास सत्वरं तावहं पुरुषव्याघ्रो सुग्रीववचनात् प्रभु रूपलक्षणसम्पन्नौ कृताञ्जलिरुपस्थितः तौ परिज्ञाततत्त्वार्थौ मया प्रीतिसमन्वितौ पृष्ठमारोप्य तं देशं प्रापितौ पुरुषर्षभौ निवेदितौ च तत्त्वेन सुग्रीवाय महात्मने तयोरन्योन्यसंलापात् वृषं प्रीतिरजायत तत्र तौ प्रीतिसम्पन्नौ हरीश्वरनरेश्वरौ परस्परकृताश्वासौ कथया पूर्ववृत्तया तं ततः सान्त्वयामास सुग्रीवं लक्ष्मणाग्रजः त्रिहेतोर्वालिना भ्रात्रा निरस्तं उरुतेजसा ततस्त्वन्नाशजं शोकं रामस्याक्लिष्टकर्मणः लक्ष्मणो वानरेन्द्राय सुग्रीवाय न्यवेदयत् स श्रुत्वा वानरेन्द्रस्तु लक्ष्मणेनेरितं वचः तदासीन् निष्प्रभोत्यर्थं ग्रहग्रस्त इव अंशुमान् ततस्त्वद्गात्रशोभिनी रक्षसा ह्रियमानया यान्याभरणजालानि पादितानि महीतले तानि सर्वाणि रामाय आनीय हरियूतपाः संहृष्टा दर्शयामासुः गतिं तु न वितुस्तव तानि रामाय दत्तानि मयैवोपहृतानि च स्वनवन्ति अवकीर्णानि तस्मिन् विगतचेतसि तान्यङ्गे दर्शनीयानि कृत्वा बहुविधं तव तेन देवप्रकाशेन देवेन परिदेवितं पश्यतस्तानि रुदतः ताम्यदश्च पुनः पुनः प्रादीपयन् दाशरथेः तानि शोकहुताशनं शयितं च चिरं तेन दुःखार्तेन महात्मना मयापि विविधैर्वाक्यैः कृच्छ्रादुत्थापितः पुनः तानि दृष्ट्वा महार्हानि दर्शयित्वा मुहुर्मुहुः राघवः सह सौमित्रिः सुग्रीवे संन्यवेशयत् सतवा दर्शनातार्ये राघवः परितप्यते महता ज्वलता नित्यम् अग्निनेवाग्निपर्वतः सतवा दर्शनातार्ये राघवः परितप्यते महता ज्वलता नित्यम् अग्निनेवाग्निपर्वतः त्वत्कृते तं निद्रा च शोकचिन्ता च राघवं तापयन्ति महात्मानम् अग्न्यकारमिवाग्नयः तवा दर्शनशोकेन राघवः परिचाल्यते महता भूमिकम्पेन महानिव शिलोच्चयः काननानि सुरम्यानि नदीप्रस्रवणानि च चरन्नरदिमाप्नोति त्वामपश्यन् नृपात्मजे सत्त्वामनुजशार्दूलः क्षिप्रं प्राप्स्यति राघवः समित्रबान्धवं हत्वा रावणं जनकात्मजे सहितौ रामसुग्रीवौ उभावकुरुतां तदा
समयं वालिनं हन्तुं तव चान्वेषणं प्रति। ततस्ताभ्यां कुमाराभ्यां वीराभ्यां सहरीश्वरः किष्किन्धां समुपागम्य वाली युधि निपातितः। ततो निहत्य तरसा रामो वालिनमाहवे सर्वक्ष हरिसङ्घानां सुग्रीवम् अकरोत्पतिं। रामसुग्रीवयोरैक्यं देव्येवं समजायत। हनुमन्तं च मां विद्धि तयोर्दूतं इहागतं। स्वराज्यं प्राप्य सुग्रीवः समानीय हरीश्वरान् त्वदर्थं प्रेषयामास दिशो दश महाबलान्। आदिष्टा वानरेन्द्रेण सुग्रीवेण महोजसा अत्रिराजप्रतीकाशाः सर्वदा प्रस्थिता महीं। तदस्तु मार्गमानास्ते सुग्रीववचनानुगाः चरन्ति वसुधां कृष्णां वयमन्ये च वानराः। अङ्गतो नाम लक्ष्मीवान् वालिसूनुर्महाबलः प्रस्थितः कपिशार्दूलः त्रिभागबलसंवृतः। तेषां नो विप्रनष्टानां विन्ध्ये पर्वतसत्तमे वृषं शोकपरीतानाम् अहोरात्रगणागताः। ते वयं कार्यनैराश्यात् कालस्यादिक्रमेण च भयाच्च कपिराजस्य प्राणां त्यक्तुं व्यवस्थिताः। विचित्य वनदुर्गाणि गिरिप्रस्रवणानि च अनासाद्यपदं देव्याः प्राणां त्यक्तुं व्यवस्थिताः। ततस्तस्य गिरिर्मूर्ध्नि वयं प्रायमुपास्महे दृष्ट्वा प्रायोपविष्टां च सर्वान् वानरपुङ्गवान्। वृषं शोकार्णवे मग्नः पर्यदेवयदङ्गतः तव नाशं च वैदेही वालिनश्च तथावधम्। प्रायोपवेशमस्माकं मरणं च जटायुषः तेषां न स्वामि सन्तेषात् निराशानां मुमूषतां। कार्यहेतोरिवायातः शकुनिर्वीर्यवान् महान् कृत्रराजस्य सोदर्यः सम्पादिर्नाम कृद्रराट्। श्रुत्वा भ्रातृवधं कोपात् इदं वचनमब्रवीत् यवीयान् केन मे भ्राता हतः क्व च निपातितः। एतदाख्यातुमिच्छामि भवद्भिर्वानरोत्तमाः। अङ्गदो कथयस्तस्य जनस्थाने महद्वधं रक्षसा भीमरूपेण त्वामुद्दिश्य यथा ततं। जटायुषो वधं श्रुत्वा दुःखितः स अरुणात्मजः त्वामाहसवरारोहे वसन्तीं रावणालये। तस्य तद्वचनं श्रुत्वा सम्पादे प्रीतिवर्धनम्। अङ्गदप्रमुखाः सर्वे ततः सम्प्रस्थिता वयं विन्ध्यादुद्दाय सम्प्राप्ताः सागरस्यान्तमुत्तरम्। त्वद्दर्शनकृतोत्साहः हृष्टास्तुष्टा प्लवङ्गमाः। अङ्गदप्रमुखाः सर्वे वेलोपान्तमुपस्थिताः चिन्तां जग्मुः पुनर्भीताः त्वद्दर्शनसमुत्सुकाः। अताहं हरिसैन्यस्य सागरं प्रेक्ष्य सीदतः व्यवधूय भयं तीव्रं योजनानां शतं प्लुतः। लङ्का चापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणश्च मया दृष्टः त्वं च शोकपरिप्लुता। एतत्ते सर्वमाख्यातं यथा वृत्तं अनिन्दिते अभिभाषस्व मां देवी दूतो दाशरथोरहं। तं मां रामकृतोद्योगं त्वन्निमित्तम् इहागतं। सुग्रीवसचिवं देवी बुध्यस्व पवनात्मजं कुशली तव काकुत्स्थः सर्वशस्त्रभृताम्बरः। गुरोराराधने युक्तो
लक्ष्मणश्च सुलक्षणः तस्य वीर्यवतो देवी बद्धुस्तव हिते रतः अहमेकस्तु सम्प्राप्तः सुग्रीववचनादिह मयेयम् असहायेन चरता कामरूपिणा दक्षिणादिगनुक्रान्ता त्वन्मार्गविचयैषिणा तिष्ठ्याहं हरिसैन्यानां त्वन्नाशम् अनुशोचता अपनेष्यामि सन्तापं तवादिगमसंशनात् दिष्ट्या हि मम न व्यर्थं देवि सागरलङ्घनं प्राप्स्याम्यहमिदं दृष्ट्या त्वद्दर्शनकृतं यशः राघवश्च महावीर्यः क्षिप्रं त्वामभिभत्स्यते स मित्रबान्धवं हत्वा रावणं राक्षसाधिपं माल्यवान्नाम वैदेही गिरीणाम् उत्तमो गिरिः ततो गच्छति गोकर्णं पर्वतं केसरी हरिः स च देवर्षिभिर्दिष्टः पिता मम महाकपिः तीर्थेन दिपते पुण्ये शम्भसाधनमुद्धरत् तस्याहं हरिणक्षेत्रे जातो वा तेन मैथिली हनुमानिति विख्यातो लोके स्वेनैव कर्मणा विश्वासार्थं तु वैदेही बद्धुरुक्ता मया गुणाः अचिरात् राघवो देवी त्वामितो नयिता नगे एवं विश्वासिता सीता हेतुविशोककर्षिता उपपन्नैरभिज्ञानैः दूतं तमवगच्छति अतुलं च गताहर्षं प्रहर्षेण च जानकी नेत्राभ्यां वक्रपक्ष्मभ्यां मुमोच आनन्दजं जलं चारु तद्वदनं तस्याः ताम्रशुक्लायते क्षणम् अशोभत विशालाक्ष्या राहुमुक्त इवाडुराट् हनुमन्तं कपिं व्यक्तं मन्यते नान्यतेति सा अथोवाच हनुमांस्ताम् उत्तरं प्रियदर्शनाम् एतत्ते सर्वमाख्यातं समाश्वसि हि मैथिली किं करोमि कथं वा ते रोचते प्रतियाम्यहम् हते सूरे संयदि सम्पसादने कपिप्रवीरेण महर्षिचोदनात् ततोऽस्मि वायुप्रभवो हि मैथिली प्रभावतस्तत्प्रतिमश्च वानरः इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 35 सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।